दीर्घायुदायक श्री महामृत्युंजय स्तुती। ओम देवादिदेव देवेश सर्वप्राणभूतांवर प्राणिनामपि नाथस्त्वं मृत्युंजय नमोस्तुते। देहिनां जीवभूतासि जीवो जीवस्य कारणं जगतां रक्षकस्त्वं वैमृत्युचेतुं न संशयः। हेमाद्रिशिखराकार सुधाविची मनोहरे पुण्डरीकः परं ज्योतिर्मृत्युं जेतुं न संशयः। ध्यानाधार महाज्ञान सर्वज्ञानैककारणं परित्रातासि लोकानां मृत्युं जेतुं न संशयः। निहता येन कालेन सदेवासुरमानुषा गन्धर्वाप्सरश्चैव सिद्धिविद्याधरास्तथा साध्याच्च वसवो रुद्रान् तथा अश्विनी श्रुतावुभौ मारुतश्च दिशो नागा स्थावरजङ्गमास्तया मदनो दहनार्थ हि प्राक्षिपदवानरानयः जितः सोऽपि त्वया ध्यानात् जेतुं न संशयः। ये ध्यायन्ति परामूर्ति पूजयन्त्यमरायदय न ते मृत्युवंशयान्ति मृत्युं जेतुं न संशयः। त्वमोकारोऽसि वेदानां देवानां च सदाशिवः आधारशक्तिश्च शक्तीनां मृत्यु जेतुं न संशयः। स्थावरे जङ्गमेवापि यावतिष्ठति देहगः जीवत्यपत्यलोकोऽयं मृत्यु जेतुं न संशयः। सोमसूर्याग्निमध्यस्थ व्योमव्यापेन सदाशिव कालत्रय महाकाल मृत्युजेतुं न संशयः। प्रबुद्धे चाप्रबुद्धे च त्वमेव सृजसे जगत् सृष्टिरूपेण देवेश मृत्युं जेतुं न संशयः। व्योम्नि त्वं व्योमरूपोऽसि तेज सर्वत्र तेजसि ज्ञानिनां ज्ञानरूपोऽसि मृत्युं जेतुं न संशयः।